लिपिकौतुकं षष्ठं ऋषीणां साधूनां च जीवनं महामहोपाध्यायः ब्रह्मश्री राजुशास्त्री। भाषा कन्नड द्वितीयावर्तनम्। अक्षराणि गकारः ग गा गि गी गु गू गृ गृ गे गै गो गौ गं गः। लिप्यन्तरे अपि गकारः ग गा गि गी गु गू गृ गृ गे गै गो गौ गं गः। पुनः तकारः त ता ति ती तु तू तृ तृ ते तै तो तौ तं तः। लिप्यन्तरे अपि तकारः त ता ति ती तु तू तृ तृ ते तै तो तौ तं तः। अस्मिन् भागे भारतदेशस्य कस्याश्चित् देवनागरी व्यतिरिक्तायाः लिप्याः ईषत् उपस्थापनं भविष्यति। चितया लिप्या कानिचन अक्षराणि दर्शितानि भवन्ति। तदनु अस्मिन् भागे एतानि अक्षराणि यत्र कुत्रापि प्रयुक्तानि भवन्ति तदा तानि अक्षराणि चितायां लिप्याम् एव भवन्ति। भवद्भिः तत् स्मृत्वा साधुरूपेण पठनीयं भवेत्। अस्मिन् मासे द्वयोः व्यञ्जनयोः गुणितरूपाणि दर्शितानि सन्ति। उदाहरणार्थं द्विकर्मकधातवः केचन। वित् याचने वेथते, वेथ् याचने वेथते, मन्थ् विलोडने मन्थते, मथ् विलोडने मथति, याच याच्ञायां याचति याचते, हृ हरणे हरति हरते, नी प्रापणे नयति, जि अभिभवे न्यूनीभवने न्यूनीकरणे च, जयति कृष् कर्षणे कर्षति, पच् पाके पचति पचते, वह् प्रापणे वहति वहते, दुह् प्रपूरणे दोग्धि दुग्धे, ब्रू व्यक्तायां वाचि, ब्रवीति आह ब्रूते, शास् अनुशिष्टौ शास्ति, चि चयने चिनोति, प्रच्छ ङीप्सायां पृच्छति, रुद्ध आवरणे रुणद्धि रुन्धे रुन्धे, मन्थ् विलोडने मथ्नाति, मुष् स्तेये मुष्णाति, चि चयने चपयति चययति चयति, चपयते चययते चयते। दण्ड दण्डनिपाते दण्डयति दण्डयते। गजः गीतं गायेत्, गुरुः ग्रामे गिरिणा सह गृहे गां पूजयेत्, गोपः गेहे गौरी गां गोपयेत्। उदाहरणार्थं द्विकर्मकधातवः केचन लिप्यन्तरेण। वित् याचने वेथथे, वेथ् याचने वेथते, मन्थ् विलोडने मन्थते, मथ् विलोडने मथति, याच याच्ञायां याचति याचते, हृ हरणे हरति हरते, नी प्रापणे नयति, जि अभिभवे
न्यूनीभवने न्यूनीकरणे च जयति कृष् कर्षणे कर्षति पच् पाके पचति पचते वः प्रापणे वहति वहते दुः प्रपूरणे दोग्धि दुग्धे ब्रू व्यक्तायां वाचि ब्रवीति आह ब्रूते शास् अनुशिष्टौ शास्ति चि चयने चिनोति प्रच् ङीप्सायां पृच्छति रुद्ध आवरणे रुणद्धि रुन्धे रुद्धे मन्थ विलोडने मथ्नाति मुष् स्तेये मुष्णाति चि चयने चपयति चययति चयति चपयते चययते चयते दण्ड दण्डनिपाते दण्डयति दण्डयते गजः गीतं गायेत् गुरुः ग्रामे गिरिणा सह गृहे गां पूजयेत् गोपः गेहे गौरी गां गोपयेत् मरकतवल्ली सहचरम् अमरतरुं कमपि सुलभमानमतां मार्गसहायाभिख्यकुलदैवतम् आश्रयामि सुरमुख्यम्। राजशास्त्री एवं प्रार्थयन् गुरुकुलवासम् आरब्धवान् राजुमहाशयः। रघुवंशीयानां सदृशः बाल्ये एव साङ्गोपाङ्गं वेदान् अधीत्य भिन्नेषु शास्त्रेषु पारङ्गतः अपि अभवत्। यद्यपि अध्ययने कुशलः, गृहपरिस्थितिः अविरताध्ययनाय अननुकूला अभवत्। सर्वे गुरवः राजुमहाशयस्य पाण्डित्यम् अध्ययनकौशलञ्च अश्लाघन्त। युवकस्य अध्ययने गुरूणाम् अभावः हानिं न जनयेत्, यतः सः ज्ञानपूर्णः एव जातः स्यात् इति तेषाम् अभिप्रायः। राजुशास्त्रिणः पिता मार्गसहायदीक्षितः स्वयं महान् विद्वान्, पुत्रेण प्रीतः स्वमनोभावम् एतेन श्लोकेन प्रकटीकृतवान्। यस्यात्मजो कृतकवाक्यशिरोचिचार सञ्जातमोदचरितो ममताविहीनः तत्तुल्यभाग्यरसिकः पुरुषोत्तमोऽपि नेत्येव मन्मतिरतः सुसुखः सदाहम्। मार्गसहायदीक्षितः पिता। मन्नार्गुडि नामनि अग्रहारे यस्मिन् राजुशास्त्री गार्हस्थ्यम् अयापयत्, सः गुरुकुलसमूहः अभूत्, यत्र वासः पाठः आहारः च अग्रहारस्य भारः न तु शिष्याणाम्। ज्ञाननिधौ राजुशास्त्रिणि तादृशः आदरः अग्रहारजनानां, तथैव अन्येषां पण्डितानाम् आदरपात्रम् अभवत् सः, यत् एतेन श्लोकेन प्रकटितं भवेत्। अन्यादृशीयमपदोषपदप्रयुक्तः अन्यादृशोऽयममित्तप्रतिभाविशेषः अन्यादृगेशविनयादिगुणप्रकर्षः मन्येन कश्चन बुधः सदृशोऽस्त्यमीषाम्। श्रीकृष्णानन्दयतिः समकालीयः।
बहुकालं राज्ञा पोषितः स्वीयेन प्रखरपाण्डित्येन पण्डितगोष्ठीनाम् आयोजनेन च राजसभायाः गौरवं वर्धितवान् राजुशास्त्री। अनन्तरकाले सभ्यानां केषाञ्चन कुटिलतया बाधितः राज्ञे श्लेषभरितसन्देशं सम्प्रेष्य राजपोषणम् अत्यजत्। गोपतिः सूर्याकलनात् सकलकलावृद्धिमेत्य सद्राजः मनुते तस्य तु बहुमतिमगरे नाङ्गारकमुखानाम्। राजुशास्त्री। शास्त्राणाम् अध्यापनेन सह छात्रेषु पात्रतायाः पोषणाय इतिहासपुराणेषु अन्तर्भूतानि प्रमाणानि साधनानि अभवन् राजुशास्त्रिणे। मा गृधः कस्य स्विद्धनं, सत्यं वद, धर्मं चर, प्रियं वद, चिद्वाक्कायशुद्धौ नित्यम् अभिरतः भव, अन्तर्मुखः भव, मोक्षः सर्वेषाम् इत्यादीनि चिन्तनानि नित्यं स्मरणीयानि अभवन्। स्वजीवने आचरन् आदर्शगुणान् अनुपालनीयान् अदर्शयत्। शास्त्राणां सिद्धान्तम् एकेन श्लोकेन बोधितवान् आचार्यवर्यः राजुशास्त्री। आशापाशशतानुबन्धकलना दोषाविलम्मानसं निष्कामैरिह कर्मभिः सुविहितैः शुद्धिं परां विन्दति। ध्यानेन स्थिरताम् उपैति तदनुश्रुत्यादिभिः साधनैः शुद्धाद्वैतसुखाकृतिं परिणतिं पुष्णाति पुण्यात्मनाम्। राजुशास्त्री। पितुः राजुशास्त्रिणः जीवनं चम्पूरूपेण विरचितवान् पुत्रः श्रीनीलकण्ठदीक्षितः। तस्मिन् ग्रन्थे शास्त्रिणः महत्त्वम् अधस्तनेन श्लोकेन सह वर्णयति। उभौ तौ विश्रुतौ लोके स यथा शम्भुरीश्वरः। दीक्षिता अप्पयज्वानः शास्त्रिणो राजुशास्त्रिणः। श्रीनीलकण्ठदीक्षितः पुत्रः। ईदृशमहापुरुषस्य जीवनकथा अधुना लभ्यमाना इति अस्माकं सौभाग्यं। पुनश्च संस्कृतचम्पूकाव्यरूपेण तद् वृत्तं विरचितम् इति संस्कृतप्रेमिणाम् आह्लादकरः विषयः च।